सर्वेभ्यो नमः। आधुनिककाले संस्कृतभाषायां विपुलं साहित्यं विरच्यते, प्रकाश्यते च इति तु सुविदितमेव विज्ञानाम्। यावान् विपुलसाहित्यराशिः ऊनविंशशतके विंशशतके एकविंशशतके च विरचितं वर्तते, तावतः साहित्यराशेः यदि सङ्कलनं क्रियेत तर्हि आवैदिककालात् अष्टादशशतकं यावत् साहित्यं संस्कृते विरचितं ततोपि अधिकतरं मात्रादृष्ट्या संख्यादृष्ट्या एतत् नवीनं संस्कृतसाहित्यं भवेत् इति अस्माभिः अनुमीयते। एतद्विषये पूर्वमपि मया असकृत् मन्तव्यानि स्वकीयानि प्रकटीकृतानि वर्तन्ते। अस्मिन् साम्प्रतिके काले यत् साहित्यं संस्कृतभाषायां विरच्यते तत्र नवीनाः प्रयोगाः जायन्ते, नवीनाः साहित्यविधाः समाश्रीयन्ते, नवीनाः प्रवृत्तयश्च तत्र चरितार्थतां यान्ति। आधुनिकभाषासु साहित्यस्य कश्चन नवीनः उन्मेषः परिलक्ष्यते। तत्र आङ्ग्लभाषायां शॉर्ट स्टोरी इति व्यपदिश्यमाना विधा वर्तते, हिन्दीभाषायां च कहानी इति या विधा कथ्यते। सा विधा प्राचीनसंस्कृतसाहित्येऽपि क्वचित् क्वचित् स्वकीयां छविं प्रकटीकुरुते। यथा विद्यापतेः पुरुषपरीक्षा इति कथासङ्ग्रहः वर्तते, तत्र अत्यन्तमेव रमणीयाः मनोहारिण्यः ऐतिहासिक्यः क्वचित् क्वचित् पौराणिकवृत्ताश्रिताः क्वचित् लोकवृत्ताश्रिताः कथाः लघुकथाः वा विद्यापतिना महाकविना सङ्कलिताः। एवमेव भरटकद्वात्रिंशिका इति मया ग्रन्थः सम्पादितः 32 कथानां, तत्रापि लघुकथाः कथाः वा सन्ति। किन्तु आधुनिककाले कथायाः काचन नवीना उद्भावना जाता। तद्धियापि संस्कृतगद्यकारैः संस्कृतसाहित्यकारैः नवीनदृष्ट्या कथाः विरचिताः। कथा इति नाम, कथा इति व्यपदेशः उपादीयेत अथवा कथानिका इति यथा कहानी हिंदी भाषायां तथैव कथानिका इति नाम स्वीकर्तव्यं स्यात् इत्यपि विकल्पः वर्तते। किन्तु कथा साहित्यं कथानिका साहित्यं वा अत्यन्तमेव सम्पन्नं वर्तते संस्कृतसाहित्ये। यद्यपि यावन्ति महाकाव्यानि विरचितानि तावन्ति कथासङ्कलनानि न सन्ति, क्वचित् क्वचित् न्यूनतापि दृश्यते। गुणवत्तादृष्ट्या तथापि नवीनाः कथाकाराः संस्कृतसाहित्याकाशे नक्षत्राणीव चकासन्ते। प्राचीनाः साहित्यकाराः ये अष्टादशशतके ऊनविंशतमे शतके वा विंशशतके वा प्रादुर्बभूवुः, तैरपि रमणीयाः कथाः विरचिताः। किन्तु कश्चन तादृशः कथासङ्ग्रहः एतावता कालेन न उपलभ्यते स्म, यत्र आधुनिककाले प्रायशः अतीतेषु 200 वर्षेषु यावत् कथासाहित्यं कथानिकासाहित्यं वा विरचितं तस्य प्रातिनिध्यं येन सङ्कलनेन क्रियेत, एतादृशं सङ्कलनम् एतावता क्वचित् नैव दृश्यते स्म। कानिचित् सङ्कलनानि सन्ति, यथा शिवदत्तशर्म चतुर्वेदस्य अभिनवकथानिकुञ्जः, रघुनाथद्विवेदिनः भागद्वये प्रकाशितः कथासङ्ग्रहः, प्रतिनिधि कथारचनानां सङ्ग्रहाः केचन एतादृशाः प्रकाशिताः। किन्तु सामग्र्यं तत्र नैव अवबुध्यते। समग्रं परिदृश्यं साम्प्रतिक संस्कृत कथा साहित्यस्य कथानिका साहित्यस्य वा साकल्येन नैव ज्ञायते। आचार्यवर्यः रमाकान्तपाण्डेयः आधुनिकसंस्कृतसाहित्यस्य प्रखरः अध्येता वर्तते। महान् अभिनिवेशः, तस्य गहनः अभिनिवेशः वर्तते संस्कृतसाहित्यानुशीलने, विशिष्य च
आधुनिकसंस्कृतसाहित्यानुशीलने तेन महता परिश्रमेण अभिनव सं संकलनं किञ्चन निरमायि संस्कृतकथा महोदधिः इति भागद्वयात्मकः कथासङ्ग्रहः एष मम हस्ते यो दिने परयो दिने वा समुपागतः प्रथमो भागः 870 पृष्ठेषु पर्यवस्यति। द्वितीयो भागश्च द्वितीयो भागश्च 37 पृष्ठेषु पर्यवस्यति। एवं सहस्राधिकपृष्ठात्मकः ग्रन्थः महाग्रन्थो वा अयं वर्तते। तत्र गहनम् अन्वेषणं कृत्वा वस्तुतः संस्कृत आधुनिक संस्कृत कथा साहित्यस्य प्रतिनिधि संकलन निर्माणाय महान् परिश्रमः अपेक्षते। तादृशं परिश्रमं कृत्वा विशिष्य पत्रिकाः याः प्रकाशिताः ऊनविंश शतके विंश शतके तासु पत्रिकासु अत्यन्तमेव दुर्लभा सामग्री वर्तते। अद्भुताः लेखाः क्वचित् क्वचित् सन्ति। शास्त्रविमर्शो वर्तते। तथैव उपन्यासाः प्रकाशिताः। नोवेल् इति या विधा संज्ञप्यते तस्यां विधायामपि विपुलं साहित्यं विरचितं। बहवः उपन्यासाः संस्कृतपत्रिकासु धारावाहिकं प्रकाशिताः। कथानिकास्तु अत्यन्तमेव रमणीयाः बह्व्यः कथाः संस्कृतपत्रिकासु प्रकाशिताः। ताः पत्रिकाः विलुप्ताः। क्वचित् क्वचित् पुस्तकालयेषु प्राचीनपुस्तकालयेषु अवशिष्यन्ते। मधुरवाणी पत्रिका वर्तते, संस्कृतमञ्जूषा वर्तते, विज्ञानमञ्जूषा वर्तते। एवमेव बह्व्यः पत्रिकाः प्राचीन संस्कृत आधुनिक संस्कृत साहित्य संरक्षणाय ऊनविंश शतके विंश शतके च या निस्सारिताः संस्कृतसेवकैः पञ्चशताधिकं पत्रिकाः प्रायशः अतीतेषु 200 वर्षेषु प्रकाशिताः। प्रायशः सर्वाः विलुप्ताः सन्ति। तेषां संकलनाय तादृशः प्रयासः न अस्माभिः कृतः येन साहित्यस्य महानयं निधिः संरक्षेत। किन्तु रमाकान्त पाण्डेयेन अन्विष्य एतासु संस्कृतपत्रिकासु याः रमणीयाः कथाः प्रकाशिताः ताः अपि अत्र सङ्कलिताः। अस्मिन् अभिनव संस्कृतकथासङ्कलने संस्कृतकथा महोदधि संज्ञप्ते संस्कृतकथा गङ्गा या वर्तते आधुनिककालस्य क्वचित् विलुप्ता सरस्वती व क्वचित् अन्तःसलिला तस्यान्वेषणं विधाय भागीरथप्रयासं कृत्वा संस्कृतकथामहोदधौ इयं साम्प्रतिकी संस्कृतगङ्गा सङ्गमिता सङ्गमं प्रापिता अनेन विदुषा इति अयं वर्धाप्यते। संस्कृतकथासाहित्ये साम्प्रतिक्यो याः प्रवृत्तयः सन्ति तत्र कश्चन विशेषः वर्तते। साहित्येन यदा अस्माभिः पौलनिकम् अध्ययनं विधीयते पौराणिक्यः कथाः क्वचित् क्वचित् विरच्यन्ते। किन्तु समकालिकः समाजः परामृश्यते। क्वचित् नवीना शैली स्फुरति। अस्तित्ववादः नवीना या धारा वर्तते विचारधारा वर्तते सा क्वचित् स्फुरति। क्वचित् चेतना प्रवाह शैली नवीना शैली स्फुरति। क्वचित् पौराणिकी शैली अपि स्फुरति। नाना विषयाः उत्थापिताः संस्कृतकथासु। पारिवारिकजीवनं विमृष्टं, नवीनं सामाजिकजीवनं विमृष्टं, राजनैतिक्यः स्थितयः चित्रणं गमिताः। मनोभावानां मार्मिकं चित्रणमपि क्वचित् क्वचित् साम्प्रतिक संस्कृतकथासु कथानिकासु वा विहितम्।
एतादृशं यद्विपुलं कथा वाङ्मयं साम्प्रतिकं वर्तते संस्कृते तस्य वैभवं भागद्वयात्मकेन अनेन नवीन प्रतिनिधि सांप्रतिक संस्कृत कथा संकलनेन ज्ञातुं सुशकम्। महांश्च कथानिधि अनेन संस्कृत कथा महोदधिना संरक्षितः। अयं संस्कृत कथा महोदधिः भागद्वयात्मकः साहित्याकादम्या नवदेहलीस्थया एषमः प्रकाशितः। भागद्वयात्मकस्यास्य मूल्यं वर्तते अत्र यथा सूचितम् अष्टशतं रूप्यकाणि प्रथमभागस्य वर्तते, तथैव च द्वितीयभागस्य मूल्यं 600 रूप्यकाणि वर्तते इति। बहुमूल्यं वर्तते सामग्री दृष्ट्या। संकलनम् इदं बहुमूल्यं वर्तते। प्रथमे भागे 83 कथाः संकलिताः सन्ति, द्वितीये भागे 82 कथाः संकलिताः सन्ति। साकल्येन द्वयोर्भागयोः 65-100 कथाः कथानिकाः वा संकलिताः। प्रथमे भागे ऊनविंश शतकात् 55 ऊनविंशशतं वर्षं यावत् लब्धजनुषां कथाकाराणां 83 कथानिकाः संकलिताः। केचन सुविदिताः कथाकाराः अत्र इस पदं नैव अलभन्त। द्वित्राः तादृशाः सन्ति, यथा मण्डिकलसीयेन रामशास्त्री सीतारावण संवाद झरी काव्य प्रणेता। तस्य कथा संग्रह कश्चन प्रकाशितः ज्ञायते, संस्कृत कथा सप्ततिः। अयं तु महान् पंडितः गद्यकारः चंपूकारः वर्तते। काव्यकारोऽपि अत्यन्तमेव शास्त्रकाव्य प्रणेता वर्तते, निपुणः शास्त्रकाव्य प्रणेता वर्तते। एतस्य कथा संकलनं पुरा प्रकाशितम् ऊनविंश शतके। तथैव हरिदत्त पालीवाल शर्मा तस्य कथा संकलनद्वयं प्राकाश्यतां गतं, बन्दी जीवनं जीवनं मरणं च। किन्तु इदानीं किं क्रियेत? हरिदत्त पालीवाल निर्भयस्य प्रायशः समग्रं साहित्यं विलुप्तं। तेन प्रकाशितं रावणवध महाकाव्यं तेन प्रकाशितं। काव्य संकलनानि बहूनि प्रकाशितानि। क्रांति विषयमवलम्ब्य आंग्ल शासनं विरुद्ध्य नाना गीतानि तेन प्रणीतानि। कानिचित् गीतानि पत्रिकासु यानि यानि प्रकाशितानि तानि क्वचित् मया संकलितानि तानि लभ्यन्ते। किन्तु गद्यम् अत्यन्तं प्राञ्जलं तस्य वर्तते। अमृतलता पत्रिकायाम् अत्यन्तमेव रमणीयाः सुपाठ्याः प्रसादगुणालङ्कृताः गद्यरचनाः कथारचनाश्चापि श्रीपाद दामोदर सातवलेकरेण प्रकाशिताः हरिदत्त पालीवाल निर्भयस्य। ताः अपि लब्धुं शक्येरन्, किन्तु द्वित्राः अपवादस्वरूपम् एतादृशाः महान्तः कथाकाराः गद्यकाराः अत्र पदं नैव अलभन्त। अनन्ताचार्यः तस्य कथामञ्जरी इति कथासङ्ग्रहः क्वचित् प्रकाशितः। गोस्वामी हरिवल्लभ शास्त्री वर्तते, तस्यापि ललितकथा कल्पलता इति कथासङ्ग्रहः ऊनविंश शतके क्वचित् प्रकाशितम्। इदानीं महत् साहित्यं विलुप्तम्। एतत् साहित्यं रमाकान्तपाण्डेयेन अन्विष्यापि नैव प्राप्तम्। अतएव एतेषां कथाकाराणां रचनाः अत्र नैव स्थानं गमिताः। किन्तु यावन्तः महान्तः कथाकाराः केचन तु इदं प्राथम्येन अत्र कथाकर्तृत्वेन ज्ञायन्ते। मधुसूदन ओझा महामहोपाध्यायः महान् पंडितः वेदभाष्यकारः। तस्य बुद्ध जन्म कथानकं दुःखिनीबाला इति तु ज्ञायते, क्वचित् उपन्यासरूपेणापि सन्दर्भीक्रियते। रमानाथ भट्टस्य सिन्धुवादस्य सिन्धुयात्रा, लक्ष्मणशास्त्री तेलङ्गस्य अयमपि उपन्यासशैल्या
विरचितः वर्तते ग्रन्थः। क्वचित् क्वचित् उपन्यासकथानिकयोः सीमारेखा विलुप्यते। केचन लघवः उपन्यासाः क्वचित् कथानिका इति गृह्यन्ते। क्वचित् क्वचित् बृहदाकारः कथानिकः उपन्यास इति परामृश्यन्ते, किन्तु मम धिया उपन्यासकथानिकयोः नोवेल् शॉर्ट् स्टोरी इत्येतयोः महान् भेदो वर्तते। समग्रं जीवनं, जीवनस्य नानादशाः, समाजस्य समग्रस्य चित्रणं यदा भवति तदा उपन्यास इति विधा जागर्ति तत्र। यदा जीवनस्य काचन एका परिस्थितिः, केचन प्रसंगाः परामृश्यन्ते, तदपि तत्रापि तत्र अन्वितिः सर्वथा अपेक्षते। एवं पंचसंध्यात्मकं पंचावस्था समन्वितं यद्वस्तु भवति तत्र तु उपन्यासः भवति, यत्र खण्डकाव्यवत् कश्चन प्रसङ्गविशेषः रमणीयतया चित्रणं प्राप्यते, तत्र कथानिका शॉर्ट स्टोरी कहानी वा भवति इति विवेकस्तु अवश्यं रक्ष्यः। संस्कृतकथाकारेषु प्रायशः अयं विवेकः लुप्यते। किं क्रियेत? किन्तु शिवराजविजयकारेण, महापंडितेन कविना उपन्यासकारेण अंबिकादत्तव्यासेन गद्यकाव्यविमर्श इति ग्रन्थे सोपज्ञे का कथा कश्च उपन्यासः इति तत्र लक्षणं विहितम्। तल्लक्षणमपि अस्माभिः चिन्तनीयम्। प्रथमे भागे मधुसूदन ओझा, रमानाथ भट्ट, लक्ष्मण शास्त्री तेलंगः, गिरिधर शर्मा चतुर्वेदः, सूर्यनारायण व्याकरणाचार्य, भट्ट मथुरानाथ शास्त्री। अयं तु पिता संस्कृत आधुनिक संस्कृत साहित्यस्य मन्यते भट्ट मथुरानाथ शास्त्री। क्षमादेवी राव महान् कविर्वर्तते। इयं कविशब्दः पुल्लिङ्गे भवति, स्त्रीलिङ्गे अपि भवति, महती कविर्भवति इत्यपि वक्तव्यम्। युगप्रवर्तिका वर्तते साहित्यकर्तृत्वेन। अस्याः कथाः तथा अस्माभिः नैव अवधानं प्रापिताः। तत्र ग्रामज्योतिः, कथापञ्चकम्, कथामुक्तावली इति कथासङ्कलनत्रयं क्षमादेवी राव वर्यायाः वर्तते। कीदृशी दृष्टिर्वर्तते तस्याः। यूरोपीय साहित्यमधीतं, नवीनं साहित्यमधीतं, प्रतिभा वर्तते। कथानिकायाः कीदृशः निर्वाहः भवति इति सा जानाति। मायाजालम् इति कथा अत्र संगृहीता। अद्भुतं कथा वस्तु तत्र वर्तते। पंच महिलाः, चतस्रो वा महिलाः एकस्मिन् स्थाने मिलन्ति, स्वकीयं स्वकीयं जीवनवृत्तं श्रावयन्ति, किन्तु तत् जीवनवृत्तं एकमेव पुरुषं केन्द्रीकृत्य प्रवर्तते इति ताः न जानन्ति। यः ज्योतिर्विद् मूकः शृणोति, असौ जानाति, किन्तु सर्वं रहस्यं तिष्ठति। तत्र महती विडम्बना आधुनिक जीवनस्य विजृम्भते। मनुष्यचरित्रस्य नाना अन्तर्विरोधाः तत्र क्षमादेवी राव वर्यः चित्रणं गमिता। एतादृशी कुशलकथाकर्त्री इयं वर्तते। सम्यक् समादरः तस्याः क्षमादेवी राव वर्यायाः नैव विहितः। यतोहि कस्मिंश्चित् विश्वविद्यालये प्राध्यापिका प्रोफेसर पदं सा नैव अलभत। संस्कृतानुरागवशात् विपुलं साहित्यं तया लिखितं। तस्यापि मायाजालम् इति कथा, सापि कथा प्रतिनिधि कथा वर्तते तस्याः, सा अत्र संकलिता। दिव्यदृष्टिः इति कथा तु प्रकाशिता, नारायण शास्त्री खिस्ते वर्यस्य पठिता वर्तते। अलौकिकं तत्त्वं तत्र वर्तते। कोला व्यासराज शास्त्री प्रथितः साहित्यकारः वर्तते। क्षितीश चंद्र चट्टोपाध्याय मंजूषा पत्रिकायाः संपादकः। यदा अहं बालः आसं तदा मंजूषा पत्रिका अस्माकं गृहे आगच्छति स्म। अहं बालकः सन्नपि मंजूषा पत्रिकायाः लेखान् पठामि स्म। विद्यालये अहम् आसम्। तत्र विशालं विपुलं साहित्यं, सम्पन्नं साहित्यं क्षितीश चंद्र चट्टोपाध्यायेन मंजूषा पत्रिकायां प्रकाशितम्। तस्याः पत्रिकायाः यावन्तः अङ्काः उपलभ्यन्ते तावन्तः संगृह्य प्रतिनिधि संकलनं केवलं मंजूषा पत्रिकायाः प्रकाशयितुं शक्यते। तादृशः प्रस्तावोऽपि मया कृतः, किन्तु प्रस्तावः विधीयन्ते, क्रियान्विताः न भवन्ति। एवं
क्षितिश्चन्द्र चट्टोपाध्यायानन्तरं महालिङ्गशास्त्री महाकविः वर्तते, महान् नाट्यकारोऽपि वर्तते, रमणीयानि रूपकाणि अनेन प्रणीतानि। अयमपि प्रतिभासम्पन्नः साहित्यकारः वर्तते। अप्पयदीक्षितवंशान्वयः वर्तते अयम्। अयमपि विश्वविद्यालये पाठशालासु संस्कृतविद्यालयेषु अध्यापनं नैव अकरोत्, अधिवक्ता आसीत्, किन्तु संस्कृते अनतिसाधारणी नैपुणी संस्कृतभाषा रचनायां प्रतिभासम्पन्नस्यास्य महाकवेः गद्यकारस्य वर्तते। तस्यापि कथा एका अत्र सङ्कलिता। बलदेव उपाध्यायस्तु ज्ञायते एव, तस्य अपाला आत्रेयी इति कथा अत्र सङ्कलिता। केदारनाथ शर्मा सारस्वतः काशीस्थ संस्कृतपण्डितेषु सर्वथा स्मरणीयः, प्रातः स्मरणीयो वर्तते। उदारः पंडितः वर्तते। तस्यापि बालसम्राट् स्कन्दगुप्तः इति ऐतिहासिकी कथा अत्र वर्तते। गोस्वामी हरिकृष्ण शास्त्री, पृथ्वीचन्द्र शर्मा शास्त्री राजस्थान वास्तव्यः, श्यामानंद झा बिहार देश वास्तव्यः, अत्यन्तमेव संवेदनशीलः रचनाकारः संस्कृतस्य वर्तते। कविरपि अत्यन्तमेव स्पृहणीयः कविर्वर्तते संस्कृतस्य। सोऽपि प्रायशः उपेक्षितः वर्तते। जगन्नाथ पाठक वर्येण महता प्रयासेन श्यामानंद झा वर्यस्य काव्यानि संकलितानि। अस्यापि कथा संकलिता अत्र वर्तते। गणेश राम शर्मा तु विपुलं साहित्यम् असृजत्, कथाकारत्वेनापि ज्ञायते। तस्य मूढचिकित्सा इति कथा अत्र संकलिता। पट्टाभिराम शास्त्री धूमशकटयात्रा इति निबन्धः तस्य अत्र वर्तते। कथा इयं नास्ति, कथानिका नास्ति यथा मया दृष्टा। ट्रेवलाग यात्रा वृत्तान्तम् इति या नवीना विधा वर्तते। ट्रेवलाग विधायां यात्रा वृत्तान्त विधायामपि विपुलं साहित्यं संस्कृते प्रणीतं। क्षमादेव वर्यैव विचित्र परिषद यात्रा इति ट्रेवलाग यात्रा वृत्तान्तं वा लिखितं। नारायण शास्त्री काङ्करेणापि यात्रा वृत्तान्तः अत्यन्तमेव प्रौढ संस्कृतेन प्रणीतः। एवमेव टी गणपति शास्त्रिना सेतुयात्रा इति यात्रा वृत्तान्तः प्रणीतः। तत् अत्रापि यात्रा वृत्तान्त कथानिकयोः, कथानिका यात्रा वृत्तान्तयोः विवेकः करणीयः। यात्रा वृत्तान्तेऽपि क्वचित् क्वचित् नेरेशन् शैली भवति, कथा कथन शैली भवति। अहं तत्र प्राप्तः तस्मिन् स्थाने मया एतत् दृष्टम् इति वर्णनं क्रियते, किन्तु सा तु सत्या घटना। स्वकीयस्य जीवनस्य कथाकारेण यात्रा मया एवं एवं विहिता इति धिया वर्ण्यते। तद् यात्रा वृत्तान्तो भवति। कथानिका या भवति तस्या विशेषः रक्षणीयाः, ज्ञातव्याः इति। पट्टाभिराम शास्त्री वर्तते, महान् पंडितः वर्तते। तस्य गद्ये एतद् लिखितः निबन्धः। सुरेन्द्र झा सुमनः काश्चन कथाकर्त्र्यः अत्र संग्रहीताः। प्रथमभागे तु प्रायशः 5-6 वा महिला कथाकाराः, कथाकर्त्र्यो वा पदं लम्बिताः सन्ति। द्वितीयभागे अधिकतरं दृश्यन्ते महिला कथाकर्त्र्यो वा महिला रचनाकाराः वा। भक्तिसुधा मुखोपाध्यायाः, अत्यन्तं रुचिकरी अस्याः कथा वर्तते। मूकोऽवधिरश्च इति अत्यन्तमेव रोचिष्णु वृत्तान्तं वर्तते। यत्र मूकस्य बधिरस्य अभिनयं करोति कश्चन जनः, यात्राकाले मां वार्तालापे नैव सज्जयन्तु अन्ये ये यातारः सन्ति इति धिया मूकोऽस्मि बधिरोऽस्मि इति लिखित्वा कर्गदे असौ सर्वान् प्रदर्शयति। अतः शान्तम् अहम् अध्ययनं करोमि रेलयाने स्थित्वा इति। अनन्तरं कीदृशी समस्या तस्य कृते भवति इति रुचिकरी घटना अत्र वर्णिता। तस्याः परिणतिरपि वर्णिता। कथानिकायां प्रसङ्गः प्रचलति, किन्तु परिणतिः का तेनैव वस्तुतः कथा कौशलं कथा कर्तुः ज्ञायते। यथा प्रेमचन्दः, एतादृशाः कथाकाराः अन्यासु भाषासु ये सन्ति तेषां कथाः पठनीयाः। ते कथं परिणतिं लम्बयन्ति। सर्वेषु प्रसङ्गेषु कथानिका न भवति, यद्वा तद्वा लिखित्वा आधुनिकी कथानिका तथा न भवति। साहित्यं तु विपुलं विरचितं, किन्तु
सर्वे कथाकाराः कथानिकायाः ये मानदण्डाः भवन्ति तान् मानदण्डान् नैव तथा चरितार्थी कुर्वन्ति कामं ते महापण्डिताः महान्तो गद्यकाराः भवेयुः प्रभुदयालुः अग्निहोत्री तस्य मुन्नाः काकाः इति रुचिकरी कथा वर्तते। द्विजेन्द्रनाथ मिश्र निर्गुणः हिंदी भाषायामपि तस्य अनतिसाधारणं नैपुणं कथाकर्तृत्वेन ज्ञायते। अत्यन्तमेव लोकप्रियः क्वचित् आसीत् द्विजेन्द्रनाथ मिश्रः निर्गुणः। संस्कृतेऽपि संस्कृतसाहित्यविभागे सम्पूर्णानन्द संस्कृतविश्वविद्यालये अयं सेवारतो बभूव, किन्तु हिंदी भाषायाः अत्यन्तमेव संवेदनशीलः भावुकः कथाकारः वर्तते। संस्कृतकथासु अपि तादृशी भावुकता अत्यन्तमेव दलितद्राक्षासमं निर्दलितं चित्तं करोति। एतादृशी कथा एतादृश्यः कथाः अनेन विरच्यन्ते। श्रीधर भास्कर वर्णेकरः प्रज्ञाभारती नेत्रज्योतिः इति तस्य कथा। अहो शीलवती भार्या इति शीर्षकेण दूर्वापत्रिकायां पुरा प्रकाशिता बच्चूलाल अवस्थीवर्याणां कथा। लोक कथा तत्त्वं तत्र राजते। लोककथा तत्त्वसमन्विताः कथानिकाः अपि विरच्यन्ते। ऐतिहासिकं कथानकम् अवलम्ब्य विरचिताः कथानिकाः अपि संस्कृते विरच्यन्ते। समकालिकं जीवनम् आश्रित्यापि कथानिकाः विरच्यन्ते। बहवः पण्डिताः अत्र सन्ति। कथाकाराः कीदृशाः सन्ति इति तु विचार्यं पटुकनाथ शास्त्री खिस्तेवर्यस्य वासन्ती इति कथा, नवल किशोर शास्त्री कांकरस्य असहाया वराकी किशोरी इति कथा, गोविंद झा वर्यस्य विषमप्यमृताय क्वचित् इति कथा वर्तते। तारापद भट्टाचार्यः अयं नूनं स्मरणीयः कथानिकाकारः वर्तते। यथा बंगलाभाषायां शरच्चंद्र चट्टोपाध्यायस्य शैली वर्तते। यादृशं जीवनस्य अध्ययनं वर्तते, ग्रामजीवनस्य विशिष्य अध्ययनं, तादृशं सूक्ष्मं पर्यवेक्षणं ग्रामजीवने समकालिकजीवने तारापद भट्टाचार्यस्य वर्तते। अस्य तु चोरनारद संवादः इति कथा संकलिता, किन्तु कथा 12 इति कथा संकलनं तारापद भट्टाचार्यस्य यद्वर्तते तत्र अत्यन्तमेव मार्मिक्याः कथाः सन्ति। संस्कृते तादृश्यः कथाः पाठं चित्तं गलितं जायते। जयमंत मिश्रः परमानंद शास्त्री पदरे मत्स्य कियत् पानीयम् इति परमानंद शास्त्रिणः निबन्धः अत्र संकलितः। कथानिका इयं नास्ति, ललितनिबन्धः वर्तते, रमणीयः निबन्धः वर्तते। ललितनिबन्धाः अपि संस्कृते बहवः लिख्यन्ते। केचन ललितनिबन्धकाराः संस्कृते प्रगल्भन्ते, ते ललितनिबन्धविशेषान् जानन्ति। इयं विरला विधा वर्तते समकालिक संस्कृतसाहित्ये। निबन्धलेखनम् अन्यत्, परीक्षार्थिनां कृते निबन्धलेखनं शास्त्रीय विषयान् आदाय वैचारिकं निबन्धलेखनं तत्तु अन्यत्। किन्तु ललितनिबन्धः फाइन् एसे यद् भवति तत्र अन्यादृशी प्रतिभा अपेक्षते। परमानंद शास्त्री वर्ये तादृशी प्रतिभा आसीत्। अतएव तस्य ललितनिबन्धः केचन मया यदा दुर्वापत्रिका मया सम्पाद्यते स्म तत्र द्वित्राः तस्य निबन्धाः मया संकलिताः। तादृशः अयं निबन्धः वदरे मत्स्य कियत् पानीयम् इति वर्तते। पुष्कर दत्त शर्मा गंगाधर भट्टः पी रामचंद्रुडु महान् पंडितः वर्तते। नगरे शृङ्गाटकम् इति रमणीया कथा तस्य वर्तते। बाबूरामः अवस्थी विपुलं साहित्यं विरचितवान्। लखीमपुर खैरी इति जनपदे जनिम् अलभत, तस्य अनघा इति कथा वर्तते। काशीनाथ मिश्रः महान् पंडितः वर्तते, महाकविरपि वर्तते। प्रेतविवाहः इति व्यङ्ग्यकथा तस्य अत्र संकलिता। विश्वनाथ मिश्रः अयमपि पंडितत्वेन पाण्डित्येन सुप्रथितो वर्तते, कविरपि वर्तते। भाटकभवनम् इति सामाजिकी कथा तस्य वर्तते। कान्तोपदेशः इति नारायण शास्त्री कांकरस्य कथा। कृष्णदत्त शर्मा कालूरी हनुमन्तरावः अयमपि विश्वविद्यालये क्वचित् प्रोपेश्वर पदं संस्कृत विभागे नैव प्राप्तवान्। अयं तु भैषिजी विभागे उस्मानिया विश्वविद्यालये आचार्यः आसीत्। किन्तु पितृपरम्परया
संस्कृतस्य पाण्डित्यं, संस्कृतस्य निपुणं ज्ञानम् अयं प्राप्तवान्। काव्यान्यपि अस्य अत्यन्तं रमणीयानि सन्ति, नवीनानि काव्यानि, नवीन विषयवस्तु, नवीन दृष्टिमादाय काव्यानि अनेन प्रणीतानि। तथैव कथाः अपि अस्य अन्यादृश्यः सन्ति। एतादृश्यः कथाः प्रायशः अन्यैर्नैव लिखिताः। अनन्तरं क्वचित् क्वचित् परवर्तिनि काले जनार्दन हेगडे, एच विश्वास इत्यादिभिः कैश्चित् कथाकारैः तादृश्यः अपि कथाः लिखिताः संस्कृते, किन्तु पूर्वतरा या सन्ततिर्वर्तते, ओल्डर जनरेशन या वर्तते संस्कृत साहित्यकाराणां, तस्यां कालूरी हनुमन्तरावः तथा नैव समादृतः। साहित्यं तु अस्य अध्येयं वर्तते। आधुनिक संस्कृत साहित्ये अवदानम् अस्य सर्वथा समादरणीयं वर्तते। अनेन वैश्विकी या परिस्थितिर्वर्तते, वैश्विक्य समस्याः या वर्तन्ते, तासाम् अध्ययनं कृत्वा मार्मिकं चित्रणं समकालिकस्य सामाजिकजीवनस्य, भारतीय पारिवारिकजीवनस्य स्वकीयासु कथासु विहितम्। तस्य कथासङ्ग्रहविषये मया अन्यत्र लिखितं, तस्यापि नातिचरामि। अन्याश्च कथा इति कथासङ्कलनं तस्य वर्तते, प्राप्तुं शक्यते। ये कथाकाराः सन्ति संस्कृते, उदयमानाः कथाकाराः ये सन्ति, तैः अध्येतव्यम् एतादृशं कथासङ्कलनम्। वीणापाणिपाठनी सर्वथा ज्ञायते, अपराजिता इति तस्याः कथा वर्तते, अपराजिता इति कथासङ्कलनमपि तस्याः वर्तते। प्यारे मोहन शर्मा, शिवदत्त शर्मा चतुर्वेदी, शिवसागर त्रिपाठी, भगीरथ प्रसाद त्रिपाठी, वागीश शास्त्री, ये पाण्डित्येन एते सर्वे ज्ञायन्ते। कथाकारः अपि सन्ति। मोहनलाल शर्मा पाण्डेयः, विषण्णापि जाता प्रसन्ना इति अस्याः कथा वर्तते। भद्रा कुण्डलकेशा इति कथा जगन्नाथपाठकस्य अत्र वर्तते, बौद्ध परम्परां परामर्शति। त्रिपादी इति कथा रेवाप्रसाद द्विवेदी वर्याणां वर्तते। कीदृशी प्रतिभा एतेषां! महाकवित्वं वर्तते, महत् पाण्डित्यं वर्तते, किन्तु यदा कथा प्रणीयते तदा अत्यन्तम् आधुनिकदृष्ट्या यथा कथा समकालिके साहित्ये प्रणीयते, तादृशी कथा सूक्ष्मपर्यवेक्षणपुरस्सरम् एभिः त्रिपादी इति कथा लिखिता। सा अत्र पदं लम्बिता इति महान् प्रमोदः। पद्मशास्त्री, नंदकिशोर गौतमोपाध्याय, देवर्षि कलानाथ शास्त्री इति तु निपुणः प्रतिभासम्पन्नः कथाकारः गद्यकारश्च वर्तते। असौ जानाति यत् कथायाः परिणतिः कथं भवेत्। केवलं प्रसङ्गनिरूपणमात्रेण कथानिका न भवति, तत्र दृष्टिः का वर्तते कथाकारस्य, तद्धिया पर्यवसानं कथं भवति कथायाः, अन्तिमः क्षणः कः कथानिकायाः। जीवनस्य दशाः चित्रिताः, किन्तु पर्यवसानं किम् इति उपसंहारः यदि न ज्ञायते कर्तुं, तर्हि कथा तथा उत्कृष्टा इति न वक्तुं शक्यते। उमाशंकर शर्मा ऋषि, कमल अभ्यंकरः इति महिला वर्तते, कमल अभ्यंकरः, रामकिशोर मिश्र, प्रभाकर शास्त्री, मेवाराम कटारा इति एच.वी. नागराज रावः विपुलं साहित्यं प्रणीतवान्। बहूनि काव्यानि तस्य सन्ति, नाटकानि सन्ति। आशा पिशाचिका इति कथा तस्य वर्तते। रामशंकरः अवस्थी महाकविः वर्तते, खण्डकाव्यानि महाकाव्यानि तस्य ज्ञायन्ते। पश्चात्तापः इति कथा तस्य वर्तते। कविराज राजेन्द्र मिश्रः प्रतिभाशाली साहित्यकारः वर्तते। साहित्यस्य सर्वासु विधासु प्रायशः प्रगल्भते अयं, निपुणं रचयति साहित्यं। तस्य नर्तकी इति कथा वर्तते, तस्य तु बहूनि कथानिका संकलनानि प्रकाशितानि सन्त्येव। बनवारीलाल गौडः, धौम्यशिष्य उपमन्युः इति कथा तस्य वर्तते। रघुनाथ द्विवेदी, असौ अपि कथाकारत्वेन स्वकीयं प्रतिभा पाटवं प्रकटीकरोति। श्वेतदूर्वा इति कथा प्रायशः 4 कथासङ्कलनानि एतस्य प्रकाशितानि सन्ति। साहित्य अकादमी पुरस्कारमपि असौ कथासङ्कलनम् अधिकृत्य प्राप्तवान्। तस्य श्वेतदूर्वा इति कथा तु अत्यन्तमेव रमणीया कथा वर्तते। तस्य मंदिर तापस कथा इति कथा अत्र संकलिता वर्तते। न ममार न जीर्यति इति मम कथा अत्र संकलिता वर्तते। मम स्मृतिरेखा इति कथा संकलनं प्रकाशितं वर्तते।
तत्रापि इयं कथा संकलिता पूर्वं दूर्वापत्रिकायां प्रकाशिता, हिन्दीभाषायामपि इयं प्रकाशिता। एवमेव हर्षदेव माधवः प्रफुल्लकुमार मिश्रः एते विज्ञाताः सुविदिताः कथाकाराः सन्ति। एतेषां कथाः अत्र संकलिताः सन्ति। अस्मिन्नेव भागे केशवचन्द्रदासस्य जनार्दन हेगडे वर्यस्य च कथाद्वयं यत् संकलितं तेन संस्कृतकथायाः उपलब्धिः ज्ञातुं शक्यते। केशवचन्द्रदासः अत्यन्तमेव भव्यरचनाकारः वर्तते। तस्य अप्रतिमैव कापि शैली वर्तते। यथा गद्ये तथैव पद्ये दुरूहत्वं क्वचित् क्वचित् प्रतीयते, किन्तु यादृशी हृदयावर्जकता अन्ततः तत्र भवति। वो कथा कथन नैपुणी पर्यवसानं च कथं भवेत् इति यत् कौशलं प्रतिभायाः तस्य कथासु प्रायशः विलोक्यते। एवमेव जनार्दन हेगडे अपि कथा कथन रीतिं जानाति, कथा पर्यवसानमपि असौ सम्यक् कथा निर्वाहं कर्तुं जानाति इति एतादृश 83 कथाकाराः प्रथमे भागे अस्य संस्कृतकथा महोदधेः संकलिताः सन्ति। महान् कथा राशिः, कथा रत्नानि बहूनि अस्मिन् संस्कृतकथा महोदधौ निपुणं पदं लम्बितानि सन्ति। परिशिष्टे च कथा कुसुमम् इति अम्बिकादत्तव्यासस्य कथा संकलनं। तत्र 25 कथाः सन्ति। अम्बिकादत्तव्यासस्य कथा कथन नैपुण्यं सर्वासु कथासु परिलक्ष्यते। एतत् कथा कुसुम संकलनं नित्यानंद शास्त्रिणा छात्राणां विद्यालयेषु गद्य साहित्य पाठनाय संकलनम् अस्यैव कथा कुसुमस्य कथा आदाय निर्मितं। तत्र मम भूमिका अपि वर्तते। तत् सद्यः प्रकाशितं वर्तते। तत्रापि अम्बिकादत्तव्यासस्य संस्कृतकथा सटीकं विविधभाष्य पुरस्सरं प्रकाशिताः सन्ति। तदपि संकलनम् अध्येयं, किन्तु एतत् अत्यन्तमेव प्रशंसनीयं विहितं रमाकान्तपाण्डेयेन यत् समग्रः कथा कुसुम ग्रन्थः 25 अम्बिकादत्तव्यास प्रणीत कथा नाम कथनिकानां संकलनं यद् वर्तते तत्सर्वं संकलनम् अत्र परिशिष्टेन समुपस्थापितम् इति प्रथमभागमधिकृत्य संक्षिप्य मया किञ्चित् मनोगतमुदीरितं। द्वितीयो भागः वस्तुतः सावकाशं सर्वाः कथाः अध्येतव्याः। समालोचना समकालिक संस्कृत साहित्यस्य प्रखरतया न भवति। अहोकार पुरस्सरं प्रशंसा क्वचित् क्वचित् भवति। तेन विपन्नता भवति रचनास्वपि। यदा समीक्षा न भवति तीक्ष्णप्रज्ञैः समीक्षकैः, तदा साहित्यकारा अपि स्वकीयां प्रतिभां निशितां विधातुं नैव क्षमन्ते। द्वितीये भागे 55 ऊनविंश वर्षाद् आरभ्य जनिं ये प्राप्तवन्तः तादृशानां संस्कृतकथाकाराणां 82 कथाकाराणां कथाः संकलिताः। तत्र प्रमोदकुमारनायकः व्यङ्ग्यं वैशिष्ट्यम् अस्य वर्तते। सिटायर इति विधाम् आदाय भव्यः रचनाः अनेन सम्यक् गुम्फिताः सन्ति। अयं व्यङ्ग्यकारेषु सर्वथा स्मरणीयः वर्तते। अस्य कथा अत्र सतीत्वं सारमप्राप्ते इति संकलिता वर्तते। विन्देश्वरी प्रसाद मिश्रः महनीयः रचनाकारः वर्तते। हिरण्यपञ्जरः तस्य मार्मिकी कथा अत्र संकलिता वर्तते। राजेन्द्र प्रसाद मिश्रः ताराशंकर शर्मा पाण्डेयः कवित्वेन ज्ञायते, पाण्डित्येन प्रथितोऽस्ति।
आत्मसमर्पणं तस्य कथा अत्र संकलिता। एवमेव यौतुका हि दंशः इति सामाजिकी कथा रामदेव साहू वर्य प्रणीता। का माता कश्च पिता इति रामसुमेर यादवस्य कथा। एचार विश्वासः कथाकारेषु सर्वथा प्रशस्यः वर्तते। अण्व अण्वणुपाध्यायः इति कथा तस्य वर्तते। एतस्य तु कथासङ्कलनानि बहूनि सन्ति। उपन्यासाः अपि अस्य वर्तन्ते एव। इच्छारामद्विवेदी प्रणवः अस्य निरीक्षणं कथा। अप्रतिमैव कापि कथा, विलक्षणैव कापि कथा वर्तते। केवलं संस्कृते एव एतादृशी कथानिका रचितुं शक्यते। एतेन एतदपि अयमपि प्रत्ययः जायते यद् यथा संस्कृते कर्तुं शक्यते तथा अन्यासु भाषासु कर्तुं नैव शक्यते। संस्कृतपाठशालायाः वृत्तान्तं पर्यायोक्तालङ्कारपुरस्सरं यथा अत्र वर्णितं परिणतिं च सर्वं वृत्तं प्रापितम् इति कथा अस्य कथम् अनेन लिखिता इति न ज्ञायते, किन्तु एतादृशी कथा इच्छारामद्विवेदी प्रणवेन लिखिता वर्तते। सा अत्र संकलिता इति तु उचितमेव कृतं। रवीन्द्रकुमार पण्डावर्योऽपि समीचीनं कथा प्रणयति। नवीनता तस्य कथासु वर्तते। जञ्जालजालम् इति कथा तस्य वर्तते। अस्मिन् भागे भावना आचार्य, नंदिता सिंघवी, शशि गुप्ता, मंजू शर्मा, एस एम लता, सुशीला देवी इति प्रमोदिनी पंडा इति पंचशः षट्वा कथाकर्त्र्यः महिला रचनाकाराः रचनाकर्त्र्यो वा पदं गमिताः इति तु अस्माकं कृते सुखदः वृत्तान्तः वर्तते। प्रमोदभारतीयः अत्यन्तम् आधुनिकदृष्टिसमन्विताः कथा प्रणयति। तस्य कथा वर्तते। भागीरथी नन्दः अतीतेषु केषुचित् वर्षेषु कथा प्रणयने संलग्नः दृश्यते। अस्य कथासु सर्वथा नावीन्यं विलसति। गद्यम् अस्य अत्यन्तमेव स्पृहणीयं भवति। एतस्य या कथा वर्तते फलितच्छद्मना जरा, अत्यन्तमेव भावपूर्णा कथा वर्तते। अत्र ययाति भावना या वर्तते, वार्धक्यं नैव कोऽपि कामयते। प्रौढपदं प्रौढावस्थां प्राप्तवान् पुरुषः वार्धक्येन बिभेति इति या कुण्ठा वर्तते, तस्या कुण्ठायाः सूक्ष्मं चित्रणम् अत्र कृतम्। आधुनिकजीवनं सूक्ष्मेक्षिकया परामृष्टं वर्तते। अन्ततश्च परिणतिः कथं क्रियेत, इयं या कुण्ठा वर्तते तस्या निस्सरणं कथं भवति, पत्न्या एकेनैव वाक्येन कथं कुण्ठा विगलति इति अत्र सम्यक् प्रदर्शितं। कथाया ईदृशी परिणतिर्भवेत् येन समग्रापि कथा नवीनं परिस्पन्दं प्राप्नोति। नवीनं नवीनां व्याख्यां समग्रोऽपि प्रसङ्गः केवलम् एकेनैव वाक्येन क्वचित् गच्छति। एतादृशी नैपुणी क्वचित् क्वचित् संस्कृतकथाकारेषु समुन्मिषति इति अनया कथया ज्ञातुं शक्यते। रमाकान्त पाण्डेयस्य साध्वी कथा वर्तते। साक्षात्कारः इति पूर्णचन्द्र उपाध्यायः सुविदितः कथाकारः वर्तते। अनुवादः अपि अनेन बहूनां कथानां विहिताः सन्ति। तस्यापि कथा अर्थ वर्तते। कथं चोरः साधु सञ्जातः इति शिक्षाप्रदा कथा सम्पदानन्दमिश्रस्य अत्र वर्तते। नारायणदासः विपुलं साहित्यं प्रणीतवान्। समकालीनसंस्कृतसाहित्यकारेषु सर्वथा स्मरणीयः वर्तते। उपन्यासोऽपि अस्य वर्तते। वह्निवलयः, कथासङ्कलनानि अस्य सन्ति, कवितासङ्कलनानि अस्य सन्ति। आधुनिकी दृष्टिः अस्य वर्तते। अस्य कथा अत्र वर्तते। मार्कटिकं, केचन युवानः नवोदिताः कथाकाराः अत्र सन्ति। बहवः सन्ति, न केवलं न केचन। तेषां कर्तृत्वं स्वागतेयं स्वागतार्हं वर्तते। तेषां साहित्ययात्रा नवीनाः नवीनान् पथपरिवर्तान् आविष्करोतु इति अहं
आशासे आविष्कुर्यादित्यहम् आशासे। एवमेव च साकल्येन त्र्यशीतिकथाः प्रथमे भागे, द्व्यशीतिकथाः कथानिकाः वा द्वितीये भागे संकलय्य पञ्चषड् पञ्चषड् पञ्चषडुत्तरशतं कथानाम् अयं महान् संग्रहः रमाकान्तपाण्डेयेन भूमिका पुरस्सरं सुसम्पाद्य सम्यक् मुद्राप्य प्राकाश्यं गमितः इत्यसौ सर्वथा वर्धापनीयः। भूमिका तु केवलं सार्धपृष्ठात्मिका वर्तते, किन्तु कथाकाराणां यथोपलब्धं परिचयः प्रदत्तः। केषाञ्चित् कथाकाराणां परिचयः नैव प्राप्तः। केवलं पञ्चत्रिंशदुत्तरशतं रचनाकाराणां परिचयः। पञ्चशदुत्तरशतं कथाकारेषु प्रायशः त्रिंशत् कथाकाराणां परिचयः अत्र नैव वर्तते। किन्तु एतावत् यत् कृतं तत्तु अत्यन्तमेव महनीयः प्रयासः वर्तते। एतेन संस्कृतसाहित्यस्य उत्कर्षः ज्ञातुं शक्यते। एतावदेव उक्त्वा संस्कृतकथासाहित्यस्य समृद्धिमधिकृत्य आधुनिकीं आधुनिकीया गतिः दिक् च वर्तते संस्कृतकथासाहित्यस्य। तद्विषये नूनम् अस्य महाग्रन्थस्य प्रकाशनेन अज्ञानान्धतिमिरो निवार्येत इति आशां प्रकटीकुर्वन् अत्रैव विरमामि। सर्वेभ्यो धन्यवादाः।